षोडशः सर्गः। प्रशस्यतु प्रशस्तव्यान् सीतां तां हरिपुङ्गवः। गुणाभिरामन् रामं च पुनश्चिन्तापरोऽभवत्। समुहूर्तमिव ध्यात्वा बाष्पपर्याकुले क्षणः। सीतामाश्रित्य तेजस्वी हनुमान् विललापः। मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया। यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः। रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः। नात्यर्थं क्षुभ्यते देवी गङ्गेव जलदागमे। तुल्यशीलवयोवृत्तां तुल्याभिजनलक्षणाम्। राघवोर्हति वैदेहीं तञ्चेयमसि ते क्षणा। तान् दृष्ट्वा नवहेमाभान् लोककान्तामिव श्रियम्। जगाम मनसा रामं वचनं चेदमब्रवीत्। अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः। रावणप्रतिमो वीर्ये कबन्धश्च निपातितः। विराधश्च हतः सङ्ख्ये राक्षसो भीमविक्रमः। वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः। 14,000 रक्षसां भीमकर्मणाम्। निहतानि जनस्थाने शरैरग्निशिखोपमैः। खरश्च निहतः सङ्ख्ये त्रिशिराश्च निपातितः। दूषणश्च महातेजा रामेण विदितात्मना। ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम्। अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतम्। सागरश्च मया क्रान्तः श्रीमान् नदनदीपतिः। अस्या हेतोर्विशालाक्ष्याः पुरी चेयमवेक्षिता। यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत्। अस्याः कृते जगच्चापि युक्तमित्येव मे मतिः। राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा। त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम्। इयं सा धर्मशीलस्य मैथिलस्य महात्मनः। सुता जनकराजस्य सीता भर्तृदृढव्रता। उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते। पद्मरेणुनिभैः कीर्णा शुभैः केदारपांसुभिः। विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः। स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी। धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः। इयं सादयिता भार्या राक्षसी वशमागता। सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता। अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनम्। सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता। या परां भजते प्रीतिं वनेऽपि भवने यथा। सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणी। सहते यातनामेतामनर्थानामभागिनी। इमां तु शीलसम्पन्नान् द्रष्टुमर्हति राघवः। रावणेन प्रमथितां प्रपामिव पिपासितः। अस्या नूनं पुनर्लाभाद्राघवः प्रीतिमेष्यति। राजा राज्यपरिभ्रष्टः पुनः प्राप्येव मेदिनीम्। कामभोगैः परित्यक्ता हीना बन्धुजनेन च। धारयत्यात्मनो देहं तत्समागमकाङ्क्षिणी। नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान्। एकस्थहृदया नूनं राममेवानुपश्यति।
भर्ता नाम परन्नार्या भूषणं भूषणादपि एषा तु रहिता तेन भूषणार्हा न शोभते दुष्करं कुरुते रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहन्न दुःखेनावसीदति इमामसितकेशान्तान् शतपत्रनिभेक्षणाम् सुखार्हान् दुःखितान् दृष्ट्वा ममापि व्यथितं मनः क्षतिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणाभ्यां सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले हिमहतनलिनीव नष्टशोभा व्यसनपरम्परया निपीड्यमाना सहचररहितेव चक्रवाकी जनकसुता कृपणान् दशां प्रपन्ना अस्या हि पुष्पावनताग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः हिमव्यपायेन च शीतरश्मिः अभ्युत्थितो नैकसहस्ररश्मिः इत्येवमर्थं कपिरन्ववेक्ष्य सीतेयमित्येव निविष्टबुद्धिः संश्रित्य तस्मिन्निषसादवृक्षे बलिहरीणां वृषभस्तरस्वी इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे 16 सर्गः 17 सर्गः ततः कुमुदषण्डाभो निर्मलोदयः प्रजगामनभश्चन्द्रो हंसो नीलमिवोदकम् साचिव्यमिव कुर्वन् स प्रभया निर्मलप्रभः चन्द्रमा रश्मिभिः शीतैः सिषेवे पवनात्मजम् सददर्श ततः सीतां पूर्णचन्द्रनिभाननाम् शोकभारैरिवन्यस्तां भारैर्नावमिवाम्भसि दिदृक्षमाणो वैदेहीं हनुमान् मारुतात्मजः सददर्श विदूरस्था राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णान् च कर्णप्रावरणान् तथा अकर्णान् शङ्कुकर्णान् च मस्तकोच्छ्वासनासिकाम् अतिकायोत्तमाङ्गीं च तनुदीर्घशिरोधराम् ध्वस्तकेशीं तथा केशीं केशकम्बलधारिणीम् लम्बकर्णललाटां च लम्बोदरपयोधराम् लम्बोष्ठीं चुबुकोष्ठीं च लम्बास्यान् लम्बजानुकाम् ह्रस्वान् दीर्घान् तथा कुब्जां विकटां वामनान् तथा कराळां भुग्नवक्त्रां च पिङ्गाक्षीं विकृताननाम् विकृताः पिङ्गळाः काळीः क्रोधनाः कलहप्रियाः कालायसमहाशूलकूटमुद्गरधारिणीः वराहमृगशार्दूलमहिषाजशिवामुखीः गजोष्ट्रहयपादीश्च निखातशिरसोपराः एकहस्तैकपादाश्च खरकर्ण्यश्वकर्णिकाः गोकर्णीर्हस्तिकर्णीश्च हरिकर्णीस्तथा पराः अतिनासाश्च तिर्यङ्नासा विनासिकाः गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः हस्तिपादा महापादा गोपादाः पादचूलिकाः अतिमात्रशिरोग्रीवा अतिमात्रकुचोदरीः अतिमात्रास्य नेत्राश्च दीर्घजिह्वानखास्तथा अजामुखीर्हस्तिमुखीर्गोमुखी सूकरीमुखीः
हयोष्ट्रखरवक्त्राश्च राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ताश्च क्रोधनाः कलहप्रियाः कराळा धूम्रकेशीश्च राक्षसीर्विकृताननाः पिबन्ति सततं पानं सदा मांससुराप्रियाः मांसशोणितदिग्धाङ्गीर्मांसशोणितभोजनाः ताददर्शकपिश्रेष्ठो रोमहर्षणदर्शनाः स्कन्धवन्तमुपासीनाः परिवार्य वनस्पतिं तस्याधस्ताच्च तां देवीं राजपुत्रीमनिन्दितां लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजां निष्प्रभां शोकसन्तप्तां मलसङ्कुलमूर्धजां क्षीणपुण्याच्युतां भूमौ तारान्निपतितामिव चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गतां भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषणां राक्षसाधिपसंरुद्धां बन्धुभिश्च विनाकृतां वियूथां सिंहसंरुद्धां बद्धां गजवधूमिव चन्द्ररेखां पयोदान्ते शारदाभ्रैरिवावृतां क्लिष्टरूपामसंस्पर्शादयुक्तामिव वल्लकीं सीतां भर्तृवशे युक्तामयुक्तां राक्षसीवशे अशोकवनिकामध्ये शोकसागरमाप्लुतां ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं ददर्श हनुमान् देवीं लतामकुसुमामिव सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता मृणालीपङ्कदिग्धेव विभाति च न भाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीं संवृतां मृगशावाक्षीं ददर्श हनुमान् कपिः तां देवीं दीनवदनामदीनां भर्तृतेजसा रक्षितां स्वेन शीलेन सीतामसितलोचनां तां दृष्ट्वा हनुमान् सीतां मृगशावनिभेक्षणां मृगकन्यामिव त्रस्तां वीक्षमाणां समन्ततः दहन्तीमिव निःश्वासैर्वृक्षान् पल्लवधारिणः सङ्घातमिव शोकानां दुःखस्योर्मिमिवोत्थितां तां क्षमां सुविभक्ताङ्गीं विनाभरणशोभिनीं प्रहर्षमतुलं लेभे मारुतिः प्रेक्ष्य मैथिलीं हर्षजानि च शुश्रूणि तां दृष्ट्वा मदिरेक्षणां मुमुचे हनुमांस्तत्र नमश्चक्रे च राघवम् नमस्कृत्वा च रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसंहृष्टो हनुमान् संवृतोऽभवत्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 17 सर्गः। 18 सर्गः। तथा विप्रेक्ष्यमाणस्य वनं पुष्पितपादपं विचिन्वतश्च वैदेहीं किञ्चिच्छेषा निशाभवत् षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां शुश्रावब्रह्मघोषांश्च सविरात्रे ब्रह्मरक्षसाम् अथ मङ्गलवादित्रशब्दैः श्रुतिमनोहरैः प्राबुध्यत महाबाहुर्दशग्रीवो महाबलः विबुध्यतु यथा कालं राक्षसेन्द्रः प्रतापवान् स्रस्तमाल्याम्बरधरो वैदेहीमन्वचिन्तयत् भृशन्नियुक्तस्तस्याञ्च मदनेन मदोत्कटः न स तं राक्षसः कामं
शशाकात्मनि गूहितुं ससर्वाभरणैर्युक्तो बिभ्रच्छ्रियमनुत्तमां तां नगैर्बहुभिर्जुष्टां सर्वपुष्पफलोपगैः वृतां पुष्करिणीभिश्च नानापुष्पोपशोभितां सदा मदैश्च विहगैर्विचित्रां परमाद्भुताम् ईहामृगैश्च विविधैर्जुष्टां दृष्टिमनोहरैः वीधिः सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणाः नानामृगगणाकीर्णां फलैः प्रपतितैर्वृताम् अशोकवनिकामेव प्राविशत्सन्ततद्रुमाम् अङ्गनाशतमात्रन्तु तं व्रजन्तमनुव्रजत् महेन्द्रमिव पौलस्त्यं देवगन्धर्वयोषितः दीपिकाः काञ्चनीः काश्चिज्जगृहुस्तत्र योषितः वालव्यजनहस्ताश्च तालवृन्तानि चापराः काञ्चनैरपि भृङ्गारैर्जह्रुः सलिलमग्रतः मण्डलाग्रान् बृंसीश्चापि गृह्यान्याः पृष्ठतो ययुः काचिद्रत्नमयीं स्थालीं पूर्णां पानस्य भामिनी दक्षिणा दक्षिणेनैव तदा जग्राहपाणिना राजहंसप्रतीकाशं छत्रं पूर्णशशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ निद्रामदपरीताक्ष्यो रावणस्योत्तमाः स्त्रियः अनुजग्मुः पतिं वीरं घनं विद्युल्लता इव व्याविद्धहारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तथा घूर्णन्त्यो मदशेषेण निद्रया च शुभाननाः स्वेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमूर्धजाः प्रयान्तन्नैरृतपतिं नार्यो मदिरलोचनाः बहुमानाच्च कामाच्च प्रिया भार्यास्तमन्वयुः स च कामपराधीनः पतिस्तासां महाबलः सीतासक्तमनामन्दो मन्दाञ्चितगतिर्बभौ ततः काञ्चीनिनादञ्च नूपुराणाञ्च निस्वनम् शुश्रावपरमस्त्रीणां स कपिर्मारुतात्मजः तञ्चाप्रतिमकर्माणमचिन्त्य बलपौरुषं द्वारदेशमनुप्राप्तं ददर्श हनुमान् कपिः दीपिकाभिरनेकाभिः समन्तादवभासितं गन्धतैलावसिक्ताभिर्ध्रियमाणाभिरग्रतः कामदर्पमदैर्युक्तं जिह्मताम्रायते क्षणम् समक्षमिव कन्दर्पमपविद्धशरासनं मथितामृतफेनाभमरजो वस्त्रमुत्तमं सलीलमनुकर्षन्तं विमुक्तं सक्तमङ्गदे तं पत्रविटपेलीनः पत्रपुष्पघनावृतः समीपमिव सङ्क्रान्तं निध्यातुमुपचक्रमे अवेक्षमाणस्तु ततो ददर्श कपिकुञ्जरः रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्महायशाः
तन्मृगद्विजसङ्घुष्टं प्रविष्टः प्रमदावनं क्षीबो विचित्राभरणः शङ्कुकर्णो महाबलः तेन विश्रवसः पुत्रः सदृष्टो राक्षसाधिपः वृतः परमनार्येभिस्ताराभिरिव चन्द्रमाः तन्ददर्श महातेजास्तेजोवन्तं महाकपिः रावणोऽयं महाबाहुरिति सञ्चिन्त्य वानरः अवप्लुतो महातेजा हनुमान् मारुतात्मजः स तथाप्युग्रतेजाः सन्निर्धूतस्तस्य तेजसा पत्रगुह्यान्तरे सक्तो हनुमान् संवृतोऽभवत् स तामसितकेशान्तां शुश्रोणीं संहतस्तनीं दिदृक्षुरसितापाङ्गामुपावर्तत रावणः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 18 सर्गः। 19 सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपं प्रावेपतवरारोह प्रवाते कदली यथा आच्छाद्योदरमूरुभ्यां बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनी दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः ददर्श सीतां दुःखार्तां नावं सन्नामिवार्णवे असंवृतायामासीनां धरण्यां संशितव्रतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः मलमण्डनचित्राङ्गीं मण्डनार्हाममण्डितां मृणालीपङ्कदिग्धेव विभाति न विभाति च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैर्यान्तीमिव मनोरथैः शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं रामां राममनुव्रतां वेष्टमानां तथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना वृत्तशीलकुले जातामाचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कुले अभूतेनापवादेन कीर्तिं निपतितामिव आम्नायानामयोगेन विद्यां प्रशिथिलामिव सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां पूजामिव परीक्षीणामाशां प्रतिहतामिव आयतीमिव विध्वस्तामाज्ञां प्रतिहतामिव दीप्तामिव दिशङ्काले पूजामपहृतामिव पद्मिनीमिव विध्वस्तां हतशूराञ्चमूमिव प्रभामिव तमोध्वस्तामुपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव पौर्णमासीमिव निशां
राहुग्रस्तेन्दुमण्डलाम् उत्कृष्टपर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टामाकुलां पद्मिनीमिव पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परया मृजयाहीनां कृष्णपक्षनिशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीमचिरोद्धृतां गृहीतामालितां स्तम्भे यूथपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराज्यामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परिक्षीणां कृशां दीनामल्पाहारां तपोधनाम् आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवं समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 19 सर्गः। 20 सर्गः। सतां परिवृतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत रावणः मां दृष्ट्वा नागनासुरो गुहमानास्तनूदरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि कामये त्वां विशालाक्षी बहुमन्यस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह किञ्चिन्मनुष्या वा राक्षसाः कामरूपिणः व्यपसर्पतु ते सीते भयं मत्तः समुत्थितम् स्वधर्मो रक्षसां भीरो सर्वथैव न संशयः गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा एवं चैतदकामान्तु न त्वां स्प्रक्ष्यामि मैथिली कामं कामः शरीरे मे यथा कामं प्रवर्तताम् देवि नेह भयङ्कार्यं मयि विश्वसि हि प्रिये प्रणयस्व च तत्त्वेन मैवं भूशोकलालसा एकवेणीधराशय्या ध्यानं मलिनमम्बरम् अस्थानेऽप्युपवासश्च नैतान्यौपायिकानि ते विचित्राणि च माल्यानि चन्दनान्यगरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्हाणि च पानानि शयनान्यासनानि च गीतं नृत्तं च वाद्यं च लभमां प्राप्य मैथिली स्त्रीरत्नमसि मैवं भूः कुरु गात्रेषु भूषणम् मां प्राप्य हि कथं नु स्यास्त्वमनर्हा सुविग्रहे
इदन्ते चारु सञ्जातं यौवनं व्यतिवर्तते यदतीतं पुनर्नैति स्रोतः शीघ्रमपामिव त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृक् न हि रूपोपमा त्वन्या तवास्ति शुभदर्शने त्वां समासाद्य वैदेही रूपयौवनशालिनीं कः पुमानतिवर्तेत साक्षादपि पितामहः यद्यत् पश्यामि ते गात्रं शीतांशुसदृशानने तस्मिंस्तस्मिन् पृथुश्रोणी चक्षुर्मम निबध्यते भवमैथिलिभार्या मे मोहमेनं विसर्जय बह्वीनामुत्तमस्त्रीणामाहृतानामितस्ततः सर्वासामेव भद्रन्ते ममाग्रमहिषी भव लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि वै तानि मे भीरु सर्वाणि राज्यं चैतदहञ्चते विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् पश्य मे सुमहद्वीर्यमप्रतिद्वन्द्वमाहवे असकृत्संयुगे भग्ना मया विमृदितध्वजाः अशक्ताः प्रत्यनीकेषु स्थातुं मम सुरासुराः इच्छमां क्रियतामद्य प्रतिकर्म तवोत्तमं सप्रभाण्यवसज्यन्तां तवाङ्गे भूषणानि च साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्मणा प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने भुङ्क्ष्व भोगान् यथा कामं पिब भीरुरमस्व च यथेष्टं च प्रयच्छत्वं पृथिवीं वा धनानि च ललस्व मयि विस्रब्धा धृष्टमाज्ञापयस्व च मत्प्रसादाल्ललन्त्याश्च ललन्तां बान्धवास्तव ऋद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे किं करिष्यसि रामेण सुभगे चिरवाससा निक्षिप्तविजयो रामो गतश्रीर्वनगोचरः व्रतिस्थण्डिलशायी च शङ्के जीवति वा न वा न हि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलप्स्यते पुरोबलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृतां न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघवः हिरण्यकशिपुः कीर्तिमिन्द्रहस्तगतामिव चारुस्मिते चारुदती चारुनेत्रे विलासिनी मनोहरसि मे भीरो सुपर्णः पन्नगं यथा क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम् अन्तःपुरनिवासिन्यः स्त्रियः सर्वगुणान्विताः यावन्त्यो मम सर्वासामैश्वर्यं कुरु जानकी मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यथा
यानि वैश्रवणे शुभ्रू रत्नानि च धनानि च तानि लोकांश्च शुश्रोणि मां च भुङ्क्ष्व यथा सुखम्। न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यस्तेजसा यशसापि वा। पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च। मयि लललने यथा सुखं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते। कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 20 सर्गः। 21 सर्गः। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाच शनैर्वचः। दुःखार्ता रुदती सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोह पतिमेव पतिव्रता। तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता निवर्तय मनोमत्तः स्वजने क्रियतां मनः। न मां प्रार्थयितुं युक्तं सुसिद्धिमिव पापकृत् अकार्यं न मया कार्यमेकपत्न्या विगर्हितं। कुलं सम्प्राप्तया पुण्यं कुले महति जातया। एवमुक्त्वा तु वैदेही रावणं तं यशस्विनी राक्षसं पृष्ठतः कृत्वा भूयो वचनमब्रवीत्। नाहमौपायिकी भार्या परभार्या सती तव। साधुधर्ममवेक्षस्व साधु साधुव्रतं चर। यथा तव तथान्येषां दारा रक्ष्या निशाचर। आत्मानमुपमां कृत्वा स्वेषु दारेषु रम्यताम्। अतुष्टं स्वेषु दारेषु चपलं चलितेन्द्रियं। नयन्ति निकृतिप्रज्ञं परदाराः पराभवम्। इह सन्तो न वासन्ति सतो वा नानुवर्तसे। तथा हि विपरीता ते बुद्धिराचारवर्जिता। वचो मिथ्या प्रणीतात्मा पथ्यमुक्तं विचक्षणैः। राक्षसानामभावाय त्वं वा न प्रतिपद्यसे। अकृतात्मानमासाद्य राजानमनये रतं। समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च। तथेयं त्वां समासाद्य लङ्का रत्नौघसङ्कुला। अपराधात्तवैकस्य न चिराद्विनशिष्यति। स्वकृतैर्हन्यमानस्य रावणादीर्घदर्शिनः। अभिनन्दन्ति भूतानि विनाशे पापकर्मणः। एवं त्वां पापकर्माणं वक्ष्यन्ति निकृता जनाः। दिष्ट्यैतद्व्यसनं प्राप्तो रौद्र इत्येव हर्षिताः। शक्या लोभयितुं नाहमैश्वर्येण धनेन वा
अनन्या राघवेणाहं भास्करेण प्रभा यथा उपधाय भुजन्तस्य लोकनाथस्य सत्कृतं कथन्नामोपधास्यामि भुजमन्यस्य कस्यचित् अहमौपायिकी भार्या तस्यैव वसुधापतेः व्रतस्नातस्य विप्रस्य विद्येव विदितात्मनः साधु रावणरामेण मां समानय दुःखितां वने वशितया सार्धं करेण्वेव गजाधिपं मित्रमौपायिकं कर्तुं रामस्थानं परीप्सता वधञ्चानिच्छता घोरं त्वयासौ पुरुषर्षभः विदितः स हि धर्मज्ञः शरणागतवत्सलः तेन मैत्री भवतु ते यदि जीवितुमिच्छसि प्रसादयस्वत्वञ्चैनं शरणागतवत्सलं मां चास्मै नियतो भूत्वा निर्यातयितुमर्हसि एवं हि ते भवेत् स्वस्ति सम्प्रदाय रघूत्तमे अन्यथा त्वं हि कुर्वाणो वधं प्राप्स्यसि रावण वर्जयेद्वज्रमुत्सृष्टं वर्जयेदन्तकश्चिरं त्वद्विधन्तु न संक्रुद्धो लोकनाथः स राघवः रामस्य धनुषः शब्दं श्रोष्यसि त्वं महास्वनं शतक्रतुविसृष्टस्य निर्घोषमशनेरिव इह शीघ्रं सुपर्वाणो ज्वलितास्या इवोरगाः इषवो निपतिष्यन्ति रामलक्ष्मणलक्षणाः रक्षांसि परिनिघ्नन्तः पुर्यामस्यां समन्ततः असम्पातं करिष्यन्ति पतन्तः कङ्कवाससः राक्षसेन्द्रमहासर्पान् स रामगरुडो महान् उद्धरिष्यति वेगेन वैनतेय इवोरगान् उपनेष्यति मां भर्ता त्वत्तः शीघ्रमरिन्दमः असुरेभ्यः श्रियं दीप्तां विष्णुस्त्रिभिरिवक्रमैः जनस्थाने हतस्थाने निहते रक्षसां बले अशक्तेन त्वया रक्षः कृतमेतदसाधु वै आश्रमन्तु तयोः शून्यं प्रविश्य नरसिंहयोः गोचरङ्गतयोर्भ्रात्रोरपनीता त्वयाधम न हि गन्धमुपाघ्राय रामलक्ष्मणयोस्त्वया शक्यं सन्दर्शने स्थातुं शुनाशार्दूलयोरिव तस्य ते विग्रहे ताभ्यां युगग्रहणमस्थिरं वृत्रस्येवेन्द्रबाहुभ्यां बाहोरेकस्य विग्रहे क्षिप्रन्तवसनाथो मे रामः सौमित्रिणा सह तोयमल्पमिवादित्यः प्राणानादास्यते शरैः गिरिं कुबेरस्य गतोऽथवालयं सभाङ्गतो वा वरुणस्य राज्ञः असंशयं दाशरथेर्न मोक्ष्यसे
महाद्रुमः कालहतोशनेरिव। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 21 सर्गः। 22 सर्गः। सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां। यथा यथा सान्त्वयिता वश्यस्त्रीणां तथा तथा, यथा यथा प्रियं वक्ता परिभूतस्तथा तथा। सन्नियच्छति मे क्रोधं त्वयि कामः समुत्थितः। द्रवतो मार्गमासाद्य हयानिव सुसारथिः। वामः कामो मनुष्याणां यस्मिन् किल निबध्यते। जने तस्मिंस्त्वनुक्रोशः स्नेहश्च किल जायते। एतस्मात् कारणान्न त्वां घातयामि वरानने। वधार्हामवमानार्हां मिथ्या प्रव्रजिते रतां। परुषाणीह वाक्यानि यानि यानि ब्रवीषि मां। तेषु तेषु वधो युक्तस्तव मैथिलीदारुणः। एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः क्रोधसंरम्भसंयुक्तः सीतामुत्तरमब्रवीत्। 2 मासौ रक्षितव्यौ मे यो वधिस्ते मया कृतः। ततः शयनमारोह मम त्वं वरवर्णिनि। ऊर्ध्वं 2 तु मासाभ्यां भर्तारं मामनिच्छतीं। मम त्वां प्रातराशार्थमालभन्ते महानसे। तां तर्ज्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं। देवगन्धर्वकन्यास्ता विषे दुर्विकृते क्षणाः। ओष्ठप्रकारैरपरा वक्त्रनेत्रैस्तथा पराः। सीतामाश्वासयामासुस्तर्जितां तेन रक्षसा। ताभिराश्वासिता सीता रावणं राक्षसाधिपम्। उवाचात्महितं वाक्यं वृत्तशौण्डीर्यगर्वितं। नूनं न ते जनः कश्चिदस्ति निःश्रेयसे स्थितः। निवारयति यो न त्वां कर्मणोऽस्माद्विगर्हितात्। मां हि धर्मात्मनः पत्नीं शचीमिव शचीपतेः। त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापि कः। राक्षसाधम रामस्य भार्याममिततेजसः। उक्तवानसि यत्पापं क्व गतस्तस्य मोक्ष्यसे। यथा दृप्तश्च मातङ्गः शशश्च सदृशो युधि। तथा मातङ्गवद्रामस्त्वन्नीचः शशवत्स्मृतः। सत्त्वमिक्ष्वाकुनाथं वै क्षिपन्निह न लज्जसे। चक्षुषोर्विषयन्तस्य न तावदुपगच्छसि। इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गळे।
क्षितौ न पतिते कस्मान्मामनार्यनिरीक्षितः तस्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च कथं व्याहरतो मां ते न जिह्वा व्यवशीर्यते असन्देशात्तु रामस्य तपसश्चानुपालनात् न त्वां कुर्मि दशग्रीव भस्मभस्मार्हतेजसा नापहर्तुमहं शक्या त्वया रामस्य धीमतः विधिस्तव वधार्थाय विहितो नात्र संशयः शूरेण धनदभ्रात्रा बलैः समुदितेन च अपोह्य रामं कस्माद्धि दारचौर्यं त्वया कृतं सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः विवृत्य नयनी क्रूरे जानकीमन्ववैक्षत नीलजीमूतसङ्काशो महाभुजशिरोधरः सिंहसत्त्वगतिः श्रीमान् दीप्तजिह्वाग्रलोचनः चलाग्रमकुटप्रांशुश्चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरस्तप्ताङ्गदविभूषणः श्रोणिसूत्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनद्धेन भुजगेनेव मन्दरः ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्यामशोकाभ्यामिवाचलः सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः उवाच रावणः सीतां भुजङ्ग इव निःश्वसन् अनयेनाभिसम्पन्नमर्थहीनमनुव्रते नाशयाम्यहमद्य त्वां सूर्यः सन्ध्यामिवौजसा इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिदेश ततः सर्वा राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णाञ्च कर्णप्रावरणान् तथा गोकर्णीं हस्तिकर्णीं च लम्बकर्णीमकर्णिकाम् हस्तिपाद्यश्वपाद्यौ च गोपादीं पादचूलिकाम् एकाक्षीमेकपादीं च पृथुपादीमपादिकाम् अतिमात्रशिरोग्रीवाम् अतिमात्रकुचोदरीम् अतिमात्रास्य नेत्राञ्च दीर्घजिह्वामजिह्विकाम् अनासिकां सिंहमुखीं गोमुखीं सूकरीमुखीं यथा मद्वशगा सीता क्षिप्रं भवति जानकी तथा कुरुत राक्षस्यः
सर्वाः क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्जयत वैदेहीं दण्डस्योद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीं पर्यतर्जयत् उपगम्य ततः शीघ्रं राक्षसी ध्यानमालिनी परिष्वज्य दशग्रीवमिदं वचनमब्रवीत् मया क्रीडमहाराज सीतया किं तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वर नूनमस्या महाराज न दिव्यान् भोगसत्तमान् विदधात्यमरश्रेष्ठस्तव बाहुबलार्जितान् अकामां कामयानस्य शरीरमुपतप्यते इच्छन्तीं कामयानस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्य समुत्क्षिप्तस्ततो बली प्रहसन्मेघसङ्काशो राक्षसः संयवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्भास्करवर्णाभं प्राविवेशनिवेशनं देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः परिवार्य दशग्रीवं विविशुस्तं गृहोत्तमं समैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिभर्त्स्य रावणः विहाय सीतां मदनेन मोहितः स्वमेव वेश्म प्रविवेश भास्वरम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 12 सर्गः। 13 सर्गः। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तः पुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः ततः सीतामुपागम्य राक्षस्यः क्रोधमूर्च्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन् पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीते न बहुमन्यसे ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीं प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः नाम्ना सविश्रवा नाम प्रजापतिसमप्रभः तस्य पुत्रो विशालाक्षी
रावणः शत्रुरावणः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे। ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत्। विवर्त्य नयनेकोपान्मार्जारसदृशेक्षणा येन देवास्त्रयस्त्रिंशद्देवराजश्च निर्जिताः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। ततस्तु प्रघसा नाम राक्षसी क्रोधमूर्च्छिता भर्त्सयन्ती तदा घोरमिदं वचनमब्रवीत्। वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेषु निवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लप्स्यसे। प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासाञ्च महाभागां त्वामुपैष्यति रावणः। समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत्। असकृद्देवतायुद्धे नागगन्धर्वदानवाः निर्जिताः समरे येन स ते पार्श्वमुपागतः। तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वन्नेच्छसेधमे। ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत्। यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वाति स्मायतापाङ्गे किं त्वं तस्य न तिष्ठसि। पुष्पवृष्टिं च तरवो मुमुचुर्यस्य वैभयात् शैलाश्च शुभ्रुपानीयं जलदाश्च यदेच्छति। तस्य नैरृतराजस्य राजराजस्य भामिनी किं त्वं न कुरुषे बुद्धिं भार्यार्थे रावणस्य हि। साधु ते तत्त्वतो देवी कथितं साधु भामिनी गृहाण सुस्मिते वाक्यमन्यथा न भविष्यसि। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे त्रयोविंशः सर्गः। चतुर्विंशः सर्गः। ततः सीतामुपागम्य राक्षस्यो विकृताननाः परुषं परुषानार्य ऊचुस्तां वाक्यमप्रियं। किं त्वमन्तःपुरे सीते सर्वभूतमनोहरे महार्हषयनूपेते न वासमनुमन्यसे। मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे। प्रत्याहारमनोरामान्न त्वं जातु भविष्यसि। त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसंगम्य विहरस्व यथा सुखम्। मानुषी मानुषं तन्तु
राममिच्छसि शोभने राज्याद्भ्रष्टमसिद्धार्थं विक्लबं त्वमनिन्दिते राक्षसीनां वचः श्रुत्वा सीता पद्मनिभेक्षणा नेत्राभ्यामश्रुपूर्णाभ्यामिदं वचनमब्रवीत् यदिदं लोकविद्विष्टमुदाहारथसङ्गताः नैतन्मनसि वाक्यं मे किल्बिषं प्रतिभाति वः न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खादत मां सर्वा न करिष्यामि वो वचः दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः तन्नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला यथा शची महाभागा शक्रं समुपतिष्ठति अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा लोपामुद्रा यथागस्त्यं सुकन्याच्यवनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदासम्मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमीपतिमनुव्रता तथाहमिक्ष्वाकुवरं रामं पतिमनुव्रता सीताया वचनं श्रुत्वा राक्षस्यः क्रोधमूर्च्छिताः भर्त्सयन्ति स्म परुषैर्वाक्यैरावणचोदिताः अवलीनः स निर्वाक्यो हनुमान् शिंशुपाद्रुमे सीतां सन्तर्जयन्तीस्ता राक्षसीरशृणोत्कपिः तामभिक्रम्य संक्रुद्धा वेपमानान् समन्ततः भृशंसन्लिलिहुर्दीप्तान् प्रलम्बान् दशनच्छदान् ऊचुश्च परमक्रुद्धाः प्रगृह्याशु परश्वधान् नेयमर्हति भर्तारं रावणं राक्षसाधिपम् सा भर्त्स्यमाना भीमाभि राक्षसीभिर्वरानना सबाष्पमपसर्पन्ती शिंशुपां तामुपागमत् ततस्तां शिंशुपां सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता तां कृशां दीनवदनां मलिनाम्बरधारिणीं भर्त्सयाञ्चक्रिरे सीतां राक्षस्यस्तां समन्ततः ततस्तां विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराला निर्णतोदरी सीते पर्याप्तमेतावद्भर्तुस्नेहो निदर्शितः सर्वात्रातिकृतं भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रन्ते मानुषस्ते कृतो विधिः ममापि तु वचः पथ्यं ब्रुवन्त्याः कुरु मैथिली रावणं भज भर्तारं सर्वरक्षसां विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनं
मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रय दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता अद्य प्रभृति सर्वेषां लोकानामीश्वरी भव अग्ने स्वाहा यथा देवी शचीवेन्द्रस्य शोभने किं ते रामेण वैदेही कृपणेन गतायुषा एतदुक्तं च मे वाक्यं यदि त्वन्न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम् अन्या तु विकटा नाम लम्बमानपयोधरा अब्रवीत् कुपिता सीतां मुष्टिमुद्यम्य गर्जति बहून्यप्रियरूपाणि वचनानि सुदुर्मते अनुक्रोशान् मृदुत्वाच्च सोढानि तव मैथिली न च नः कुरुषे वाक्यं हितं कालपुरस्कृतम् आनीतासि समुद्रस्य पारमन्यैर्दुरासदम् रावणान्तःपुरं घोरं प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धामस्माभिस्तु सुरक्षिताम् न त्वां शक्तः परित्रातुमपि साक्षात् पुरन्दरः कुरुष्व हितवादिन्या वचनं मम मैथिली अलमश्रुप्रपातेन त्यज शोकमनर्थकम् भज प्रीतिं च हर्षं च त्यजैतान्नित्यदैन्यताम् सीते राक्षसराजेन सह क्रीडयथा सुखम् जानासि हि यथा भीरो स्त्रीणां यौवनमध्रुवम् यावन्न ते व्यतिक्रामेत् तावत् सुखमवाप्नुहि उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरत्वं मदिरेक्षणे स्त्रीसहस्राणि ते सप्त वशे स्थास्यन्ति सुन्दरी रावणं भज भर्तारं सर्वरक्षसाम् उत्पाट्य वा ते हृदयं भक्षयिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रोधमूर्छिता भ्रामयन्ती महच्छूलमिदं वचनमब्रवीत् इमां हरिणलोलाक्षीं त्रासोत्कम्पिपयोधरां रावणेन हृतां दृष्ट्वा दौहृदो मे महानभूत् यकृत्प्लीहमथोत्पीडं हृदयं च सबन्धनम् आन्त्राण्यपि तथा शीर्षं खादेयमिति मे मतिः ततस्तु प्रघसा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्या नृशंसायाः पीडयाम किमास्यते निवेद्यतां ततो राज्ञे मानुषी सामृतेतिह नात्र कश्चन सन्देहः खादतेति स वक्ष्यति ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत् विशस्येमान् ततः सर्वाः समान् कुरुत पिण्डकान् विभजाम ततः सर्वा
विवादो मे न रोचते। पेयमानीयतां क्षिप्रं लेह्यमुच्चावचं बहु। ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत्। अजामुख्या यदुक्तं हि तदेव मम रोचते। सुराचानीयतां क्षिप्रं सर्वशोकविनाशिनी। मानुषं मांसमास्वाद्य नृत्यामोथ निकुम्भिलाम्। एवं सम्भर्त्स्यमाना सा सीता सुरसुतोपमा। राक्षसीभिः सुघोराभिर्धैर्यमुत्सृज्य रोदिति। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 24 सर्गः। 25 सर्गः। अथ तासां वदन्तीनां परुषं दारुणं बहु। राक्षसीनामसौम्यानां रुरोधजनकात्मजा। एवमुक्ता तु वैदेही राक्षसीभिर्मनस्विनी। उवाच परमत्रस्ता भाष्पगद्गदया गिरा। न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामं खादत मां सर्वा न करिष्यामि वो वचः। सा राक्षसी मध्यगता सीता सुरसुतोपमा। न शर्मलेभे दुःखार्ता रावणेन च तर्जिता। वेपते स्माधिकं सीता विशन्तीवाङ्गमात्मनः। वने यूथपरिभ्रष्टा मृगीकोकैरिवार्दिता। सात्वशोकस्य विपुलां शाखामालम्ब्य पुष्पितां। चिन्तयामास शोकेन भर्तारं भग्नमानसा। सा स्नापयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः। चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति। सा वेपमाना पतिता प्रवाते कदली यथा। राक्षसीनां भयत्रस्ता विवर्णवदनाभवत्। तस्याः सा दीर्घविपुला वेपन्त्या सीतया तदा। ददृशे कम्पिनी वेणी व्यालीव परिसर्पति। सा निःश्वसन्ती दुःखार्ता शोकोपहतचेतना। आर्ता व्यसृजदश्रूणि मैथिली विललाप च। हा रामेति च दुःखार्ता हा पुनर्लक्ष्मणेति च। हा श्वश्रु मम कौसल्ये हा सुमित्रेति भामिनी। लोकप्रवादः सत्योऽयं पण्डितैः समुदाहृतः। अकाले दुर्लभो मृत्युः स्त्रिया वा पुरुषस्य वा। यदाहमेवं क्रूराभिः राक्षसीभिरिहार्दिता। जीवामि हीना रामेण मुहूर्तमपि दुःखिता। एषाल्पपुण्या कृपणा विनशिष्याम्यनाथवत्। समुद्रमध्ये नौः पूर्णा वायुवेगैरिवाहता। भर्तारन्तमपश्यन्ती राक्षसी वशमागता। सीदामि खलु शोकेन कूलन्तो यहतं यथा।
तं पद्मदलपत्राक्षं सिंहविक्रान्तगामिनं धन्याः पश्यन्ति मे नाथं कृतज्ञं प्रियवादिनं सर्वथा तेन हीनाय रामेण विदितात्मना तीक्ष्णं विषमिवास्वाद्य दुर्लभं मम जीवितं कीदृशं तु महापापं मया जन्मान्तरे कृतं येनेदं प्राप्यते दुःखं मया घोरं सुदारुणं जीवितं त्यक्तुमिच्छामि शोकेन महतावृता राक्षसीभिश्च रक्षन्त्या रामो नासाद्यते मया धिगस्तु खलु मानुष्यं धिगस्तु परवश्यताम् न शक्यं यत्परित्यक्तुमात्मच्छन्देन जीवितम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 25 सर्गः। 26 सर्गः। प्रसक्ताश्रुमुखी त्वेवं ब्रुवन्ती जनकात्मजा अधोगतमुखी बाला विलप्तुमुपचक्रमे उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति उपावृत्ता किशोरीव विवेष्टन्ति महीतले राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमथ्याहमानीताक्रोशति बलात् राक्षसी वशमापन्ना भर्त्स्यमाना सुदारुणं चिन्तयन्ती सुदुःखार्ता नाहं जीवितुमुत्सहे न हि मे जीवितेनार्थो नैवार्थैर्न च भूषणैः वसन्त्या राक्षसी मध्ये विना रामं महारथम् अश्मसारमिदन्नूनमथवाप्यजरामरम् हृदयं मम येनेदं न दुःखेनावशीर्यते धिङ्मामनार्यामसतीं याहन्तेन विना कृता मुहूर्तमपि रक्षामि जीवितं पापजीविता का च मे जीविते श्रद्धा सुखे वा तं प्रियं विना भर्तारं सागरान्ताय वसुधायाः प्रियं वदं भिद्यतां भक्ष्यतां वापि शरीरं विसृजाम्यहं न चाप्यहं चिरं दुःखं सहेयं प्रियवर्जिता चरणेनापि सव्येन न स्पृशेयन्निशाचरं रावणं किं पुनरहं कामयेयं विगर्हितं प्रत्याख्यातं न जानाति नात्मानन्नात्मनः कुलं यो नृशंसस्वभावेन मां प्रार्थयितुमिच्छति छिन्ना भिन्ना विभक्ता वा दीप्ते वाग्नौ प्रदीपिता रावणन्नोपतिष्ठेयं किं प्रलापेन वश्चिरं ख्यातः प्राज्ञः कृतज्ञश्च सानुक्रोशश्च राघवः सद्वृत्तो निरनुक्रोशः शङ्के मद्भाग्यसंक्षयात् राक्षसानां सहस्राणि जनस्थाने 14
येनैकेन निरस्तानि समाङ्किन्नाभिपद्यते निरुद्धा रावणेनाहमल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणं हन्तुमाहवे विराधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः समाङ्किन्नाभिपद्यते कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शना न तु राघवबाणानां गतिरोधो भविष्यति किन्नु तत्कारणं येन रामो दृढपराक्रमः रक्षसापहृतां भार्यामिष्टान्नाभ्यवपद्यते इह स्थां मान्न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी धर्षणं मर्शयिष्यति हृतेति योऽधिगत्वा मां राघवाय निवेदयेत् गृध्रराजोऽपि सरणे रावणेन निपातितः कृतं कर्म महत्तेन मां तथाभ्यवपद्यता तिष्ठता रावणद्वन्द्वे वृद्धेनापि जटायुषा यदि मामिह जानीयाद्वर्तमानान् स राघवः अद्य बाणैरभिक्रुद्धः कुर्याल्लोकमराक्षसम् विधमेच्च पुरीं लङ्कां शोषयेच्च महोदधिं रावणस्य च नीचस्य कीर्तिन्नाम च नाशयेत् ततो निहतनाथानां राक्षसीनां गृहे गृहे यथाहमेवं रुदति तथा भूयो न संशयः अन्विष्य रक्षसान् लङ्कां कुर्याद्रामः स लक्ष्मणः न हि ताभ्यां नृपुर्दृष्टो मुहूर्तमपि जीवति चिता धूमाकुलपथा गृध्रमण्डलसङ्कुला अचिरेण तु लङ्केयं श्मशानसदृशी भवेत् अचिरेणैव कालेन प्राप्स्याम्येव मनोरथं दुष्प्रस्थानोऽयमाख्याति सर्वेषां वो विपर्ययम् यादृशानीह दृश्यन्ते लङ्कायामशुभानि वै अचिरेणैव कालेन भविष्यति हतप्रभा नूनं लङ्का हते पापे रावणे राक्षसाधमे शोषं यास्यति दुर्धर्षा प्रमदा विधवा यथा पुण्योत्सवसमृद्धा च नष्टभर्त्री स राक्षसी भविष्यति पुरी लङ्का नष्टभर्त्री यथाङ्गना नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे श्रोष्यामि न चिरादेव दुःखार्तानामिह ध्वनिम् सान्धकारा हतद्योता हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निदग्धा रामसायकैः यदि नाम सशूरो मां रामो रक्तान्तलोचनः जानीयाद्वर्तमानां हि रावणस्य निवेशने अनेन तु नृशंसेन रावणेनाधमेन मे
समयो यस्तु निर्दिष्टस्तस्य कालोऽयमागतः स च मे विहितो मृत्युरस्मिन् दुष्टे न वर्तते। अकार्यं ये न जानन्ति नैरृताः पापकारिणः अधर्मात्तु महोत्पातो भविष्यति हि साम्प्रतम्। नैते धर्मं विजानन्ति राक्षसाः पिशिताशनाः ध्रुवं मां प्रातराशार्थे राक्षसः कल्पयिष्यति साहं कथं करिष्यामि तं विना प्रियदर्शनम् रामं रक्तान्तनयनमपश्यन्ति सुदुःखिता यदि कश्चित् प्रदाता मे विषस्याद्य भवेदिह क्षिप्रं वैवस्वतं देवं पश्येयं पतिना विना नाजानाज्जीवतीन् रामः समान् लक्ष्मणपूर्वजः जानन्तौ तौ न कुर्यातां नोर्व्यां हि मम मार्गणम् नूनं ममैव शोकेन सवीरो लक्ष्मणाग्रजः देवलोकमितो यातस्त्यक्त्वा देहं महीतले धन्या देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये नाथं रामं राजीवलोचनम् अथवा न हि तस्यार्थो धर्मकामस्य धीमतः मया रामस्य राजर्षेर्भार्यया परमात्मनः दृश्यमानो भवेत् प्रीतिः सौहृदन्नास्त्यपश्यतः नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति किन्नु मे न गुणाः केचित् किं वा भाग्यक्षयो मम याहं सीदामि रामेण हीना मुख्येन भामिनी श्रेयो मे जीवितान्मर्तुं विहीनाया महात्मनः रामादक्लिष्टचारित्राच्छूराच्छत्रुनिबर्हणात् अथवान्यस्तशस्त्रौ तौ वने मूलफलाशिनौ भ्रातरौ हि नरश्रेष्ठौ संवृत्तौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना घातितौ शूरौ भ्रातरौ रामलक्ष्मणौ साहमेवं गते काले मर्तुमिच्छामि सर्वथा न च मे विहितो मृत्युरस्मिन् दुःखेऽपि वर्तते धन्याः खलु महात्मानो मुनयस्त्यक्तकिल्बिषाः जितात्मनो महाभागा येषान्नस्तः प्रिया प्रिये प्रियान्न सम्भवेद्दुःखमप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां साहं त्यक्त्वा प्रियेणैव रामेण विदितात्मना प्राणास्त्यक्ष्यामि पापस्य रावणस्य गतावशम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे षड्विंशः सर्गः। सप्तविंशः सर्गः। इत्युक्ता सीतया घोरं राक्षस्यः क्रोधमूर्छिताः काश्चिज्जग्मुस्तदाख्यातुं रावणस्य तरस्विनः
ततः सीतामुपागम्य राक्षस्यो घोरदर्शनाः पुनः परुषमेकार्थमनर्थार्थमथाब्रुवन् अद्येदानीं तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मांसमेतद्यथा सुखम् सीतान्ताभिरनार्याभिर्दृष्ट्वा सन्तर्जितान् तदा राक्षसी त्रिजटावृद्धा शयानावाक्यमब्रवीत् आत्मानं खादतानार्या न सीतां भक्षयिष्यथ जनकस्य सुतामिष्टां स्नुषां दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः राक्षसानामभावाय भर्तुरस्याभवाय च एवमुक्तास्त्रिजटया राक्षस्यः क्रोधमूर्छिताः सर्वा एवाब्रुवन् भीतास्त्रिजटान्तामिदं वचः कथयस्व त्वया दृष्टः स्वप्नोऽयं कीदृशो निशि तासां श्रुत्वा तु वचनं राक्षसीनां मुखाच्युतम् उवाच वचनं काले त्रिजटा स्वप्नसंश्रितं गजदन्तमयीं दिव्यां शिबिकामन्तरिक्षगां युक्तां हंससहस्रेण स्वयमास्थाय राघवः शुक्लमाल्याम्बरधरो लक्ष्मणेन सहागतः स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तं श्वेतं पर्वतमास्थिता रामेण सङ्गता सीता भास्करेण प्रभायथा राघवश्च मया दृष्टश्चतुर्दंष्ट्रं महागजम् आरूढः शैलसङ्काशं चचार सह लक्ष्मणः ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ ततस्तस्य नगस्याग्रे ह्याकाशस्थस्य दन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्धमाश्रिता भर्तुरङ्कात् समुत्पत्य ततः कमललोचना चन्द्रसूर्यौ मया दृष्टा पाणिना परिमार्जति ततस्ताभ्यां कुमाराभ्यामास्थितः स गजोत्तमः सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः पाण्डुरर्षभयुक्तेन रथेनाष्टयुजा स्वयम् इहोपयातः काकुत्स्थः सीतया सह भार्यया लक्ष्मणेन सह भ्रात्रा सीतया सह वीर्यवान् आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम् उत्तरान् दिशमालोक्य जगाम पुरुषोत्तमः एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह राघवः न हि रामो महातेजाः शक्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गः पापजनैरिव रावणश्च मया दृष्टः क्षितौ तैलसमुक्षितः
रक्तवासाः पिबन्मत्तः करवीरकृतस्रजः विमानात् पुष्पकादद्य रावणः पतितो भुवि कृष्यमाणस्त्रिया दृष्टो मुण्डः कृष्णाम्बरः पुनः रथेन खरयुक्तेन रक्तमाल्यानुलेपनः पिबंस्तैलं हसन्नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः गर्दभेन ययौ शीघ्रं दक्षिणान् दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्चिरा भूमौ गर्दभाद्भयमोहितः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्त इव दिग्वासा दुर्वाक्यं प्रलपन् बहु दुर्गन्धं दुस्सहं घोरं तिमिरन्नरकोपमम् मलपङ्कं प्रविश्याशु मग्नस्तत्र स रावणः कण्ठे बद्ध्वा दशग्रीवं प्रमदा रक्तवासिनी कालीकर्दमलिप्ताङ्गी दिशन् यां यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुताः सर्वे दृष्टास्तैलसमुक्षिताः वराहेण दशग्रीवः शिंशुमारेण चेन्द्रजित् उष्ट्रेण कुम्भकर्णश्च प्रयाता दक्षिणान् दिशम् एकस्तत्र मया दृष्टः श्वेतच्छत्रो विभीषणः शुक्लमाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्खदुन्दुभिनिर्घोषैर्नृत्तगीतैरलङ्कृतः आरुह्य शैलसङ्काशं मेघस्तनितनिस्वनम् चतुर्दन्तं गजं दिव्यमास्ते तत्र विभीषणः चतुर्भिः सचिवैः सार्धं वैहायसमुपस्थितः समाजश्च मया दृष्टो गीतवादित्रनिस्वनः पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां लङ्काचेयं पुरी रम्या सवाजिरथकुञ्जराः सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेनाभिरक्षिता दग्धा रामस्य दूतेन वानरेण तरस्विना पीत्वा तैलं प्रनृत्ताश्च प्रहसन्त्यो महास्वनाः लङ्कायां भस्मरूक्षायां सर्वा राक्षसयोषितः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः रक्तन्निवसनं गृह्य प्रविष्टा गोमयह्रदे अपगच्छत नश्यध्वं सीतामाप्नोति राघवः घातयेत् परमामर्षि युष्मान् सार्थं हि राक्षसैः प्रियां बहुमतां भार्यां वनवासमनुव्रतां भर्त्सितां तर्जितां वापि नानुमन्स्यति राघवः तदलङ्क्रूरवाक्यैश्च सान्त्वमेवाभिधीयताम् अभियाचामवैदेहीमेतद्धि मम रोचते यस्यामेवं विधः स्वप्नो
दुःखितायां प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् भर्त्सितामपि याचध्वं राक्षस्यः किं विवक्षया राघवाद्धिभयं घोरं राक्षसानामुपस्थितम् प्रणिपातप्रसन्ना हि मैथिलीजनकात्मजा अलमेषा परित्रातुं राक्षस्यो महतो भयात् अपि चास्या विशालाक्ष्या न किञ्चिदुपलक्ष्ये विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् छाया वैगुण्यमात्रं तु शङ्के दुःखमुपस्थितम् अदुःखार्हामि मां देवीं वैहायसमुपस्थिताम् अर्थसिद्धिं तु वैदेह्याः पश्याम्यहमुपस्थितां राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत्तु श्रोतुमस्या महत्प्रियम् दृश्यते च स्फुरच्चक्षुः पद्मपत्रमिवायतम् ईषच्छहृषितो वास्या दक्षिणाया ह्यदक्षिणः अकस्मादेव वैदेह्या बाहुरेकः प्रकम्पते करेणुहस्तप्रतिमः सव्यश्चोरुरनुत्तमः वेपमानः सूचयति राघवं पुरतस्थितम् पक्षी च शाखानिलयं प्रविष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतं वाचमुदीरयानः पुनः पुनश्चोदयतीव हृष्टः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 27 सर्गः।